हरे कृष्ण। श्रीमन्नारायणीयं दशकं 93। बन्धुस्नेहं विजह्यां तव हि करुणया त्वय्युपावेशितात्मा सर्वं त्यक्त्वा चरेयं सकलमपि जगद्वीक्ष्य माया विलासं नानात्वाद्भ्रान्तिजन्यात् सति खलु गुणदोषावबोधे विधिर्वा व्यासेधो वा कथं तौ त्वयि निहितमतेः वीतवैषम्यबुद्धेः। क्षुतृष्णालोपमात्रे सततकृतधियो जन्तवः सन्त्यनन्ताः तेभ्यो विज्ञानवत्वात् पुरुष इह वरः तज्जनिर्दुर्लभैव। तत्राप्यात्मात्मनः स्यात् सुहृदपि च रिपुः यस्त्वयि न्यस्तचेताः तापोचित्तेरुपायं स्मरति स हि सुहृत् स्वात्मवैरी ततोऽन्यः। त्वत्कारुण्ये प्रवृत्ते क इह न हि गुरुः लोकवृत्तेऽपि भूमन् सर्वाक्रान्तापि भूमिः न हि चलति ततः सत्क्षमां शिक्षयेयं। गृह्णीयामीश तत्तद्विषयपरिचयेऽप्यप्रसक्तिं समीरात् व्याप्तत्वं चात्मनो मे गगनगुरुवशाद् भातु निर्लेपता च। स्वच्छस्यां पावनोऽहं मधुरवुदकवद्वह्नि वन्मास्म गृह्णां सर्वान्नीनोऽपि दोषं तरुषु तमिव मां सर्वभूतेष्ववेयां। पुष्टिर्नष्टिः कलानां शशिन इव तनोः आत्मनोऽस्तीति विद्यां तोया दिव्यस्तमार्ताण्डवदपि च तनुष्वेकतां त्वत्प्रसादात्। स्नेहाद्वाधास्तपुत्रप्रणयमृतकपोतायितो मास्म भुवं प्राप्तं प्राश्नन् सहेयक्षुधमपि शयुवत् सिन्धुवत्स्यामगाधः। मापप्तं योषिदादौ शिखिनिशलभवदो भृङ्गवत्सारभागी भूयासं किन्तु तद्वद्दनचयनवशान्माहमीश प्रणेशं। मा बध्यासं तरुण्या गज इव वशया नार्जयेयं धनौघं हर्तान्यस्तं हि माध्वी हर इव मृगवन्मामुहं ग्राम्यगीतैः। नात्या सज्जेय भोज्ये झष इव बडिशे पिङ्गळावन्निराशसुप्यां भर्तव्ययोगात् कुरर इव विभो सामिषोऽन्यैर्न हन्त्यैः। वर्तेय त्यक्तमानः सुखमतिशिशुवन्निस्सहायश्चरेयं कन्याया एकशेषो वलय इव विभो वर्जितान्योन्यघोषः। त्वच्चित्तो नावबुद्ध्यै परमिषु हृदि वक्ष्माभृदायानघोषं गेहेष्वन्यप्रणीतेषु अहिरिव निवसान्युन्दुरोर्मन्दिरेषु। त्वय्येव त्वत्कृतं त्वं क्षपयसि जगदित्योर्णनाभात् प्रतीयां त्वच्चिन्ता त्वत्स्वरूपं कुरुत इति दृढं शिक्षये पेशकारात्। विड्भस्मात्मा च देहो भवति गुरुवरो यो विवेकं विरक्तिं धत्ते सञ्चिन्त्यमानो मम तु बहुरुजा पीडितोऽयं विशेषात्। हि मे देहमोहं त्यज पवनपुराधीश यत्प्रेमहेतोः गेहे वित्ते कलत्रादिषु च विवशिताः त्वत्पदं विस्मरन्ति। सोऽयं वह्नेषु नो वा परमिह परतः साम्प्रतञ्चाक्षिकर्णत्वग्जिह्वाद्याः विकर्ष्यन्त्यवशमत इतः कोऽपि न त्वत्पदाब्जे। दुर्वारो देहमोहो यदि पुनरधुनात् अर्हि निरशेषरोगान् हृत्वा भक्तिं दृढिष्ठां कुरु तव पदपङ्केरुहे पङ्कजाक्षा। नूनं नानाभवान्ते समधिगतममुं मुक्तिदं विप्रदेहं क्षुद्रेहाहन्त मामाक्षिपविषयरसे पाहि मां मारुतेश। श्रीकृष्णाय परब्रह्मणे नमः। नारायण अखिलगुरो भगवन्नमस्ते।